व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलान् श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। अद्य पाशादिभ्यो यः खल्गोरथात् इन्नित्रकट्यचश्च विषयो देशे सोऽस्यादिरिति छन्दसः प्रगाथेषु तदधीते तद्वेद क्रतूक्तादिसूत्रान्ताट्ठक एतेषां सूत्राणां व्याख्यानं भवति। पूर्वं तत्र काशिका दृष्ट्या अनन्तरं भाष्य प्रतिपादित व्याख्यानम् अत्र यथाक्रमं भवति। पाषादिभ्यो यः इति सूत्रं यत् वर्तते अत्रापि तस्य समूहः इति सूत्रस्य अधिकारः वर्तते। फलतः पाषादिगणपठितेभ्यः प्रातिपदिकेभ्यः य इति प्रत्ययः भवति तस्य समूहः इत्येतस्मिन् विषये। यदा अत्र प्रयोगद्वयम् अत्र समागतं भवति पाश्या त्रीण्या इति। पाशानां समूह इति विग्रहे पाशशब्दात् अत्र य प्रत्यये कृते अत्र स्त्रीत्वात् अत्र पाश्या इति भवति। एवं तृण शब्दात् तृणानां समूहः त्रीण्या इति भवति। एवं रूपेण एतस्य विषये अत्र अयं प्रयोगः तत्र पाश्या इति त्रीण्या इति अत्र सिद्ध्यति अनेन सूत्रेण। पाशादिगणे तावत् पाश तृण धूम वात अंगार पोत बालक पिटक पिटाक शकट हल वन नड वन एते शब्दाः पाशादिगणे पठिताः सन्ति। भाष्यकारः एतत् सूत्रविषये कथयति यत् पाशादिभ्यो यः पाशतृणधूमवात एते शब्दाः अत्र पाशादिगणे पठिताः अत्र भाष्यकारेण स्मृताः सन्ति। तत्र अग्रे वार्तिकग्रन्थः भवति पृथग्वातादर्शनादसमूहः। पृथग्वातादर्शनादसमूहः पृथग्वातादर्शनात् अयुक्तोऽयं वाता शब्दस्य सामूहिके पाठः। तो पृथक तया वात शब्दस्य दर्शनात् नहीं तत्र क्षम्यताम्। तो पृथक तया वात शब्दस्य अदर्शनात् अत्र पृथक्तया वात शब्दस्य अदर्शनात् असमूहः इति यद्वार्तिकम् अथ च यद्भाष्यं वर्तते पृथक् वातस्य अदर्शनात् अयुक्तोऽयं वात शब्दस्य सामूहिकः पाठः न हि पृथक् वाता दृश्यन्ते इति विषये यत् प्रतिपादितमस्ति तस्य मुख्यं तात्पर्यं किम् आयाति। प्रदीपकारः वदति यत्र
वात परमाणूनाम अनेकत्वेपि वात संज्ञकस्य अवयवहिनः एकत्वात् अनेकात्वाश्रय रूप समूहानुपपत्तिः इत्यर्थः। अर्थात वात संज्ञकाः ये परमाणवः सन्ति ते अनेके भवन्ति वात परमाणूनाम् अनेकत्वे, किन्तु वात संज्ञकस्य अवयवहिनः एकत्वात् वात संज्ञकः यः अवयवी भवति सः एकः वर्तते। तो वात संज्ञकस्य विना एकत्वात्, किन्तु यः वात संज्ञकः यः अवयवी वर्तते सः यद्यपि एकः, किन्तु अतः तस्य समूह कथं भवितुमर्हति? यतो हि समूहे तत्र समूह यः भवति अनेकाश्रयः भवति, अनेकत्वाश्रय रूप समूह भवति। अतः अत्र वातानां समूह इति कथं भवितुमर्हति इति रीत्या अयं प्रश्नः अत्र वर्तते। पृथक् वातस्य अदर्शनात् असमूहः इति वार्तिकस्य, अतः च पृथक् वात शब्दस्य अदर्शनात् अयुक्तं वात शब्द सामूहिकः पाठः। न हि पृथक् वाताः दृश्यन्ते, पृथक्तया वातानां समूहः तादृशः न दृश्यते इत्यर्थः। यतो हि तत्र वात परमाणूनां यः समूहः भवति तस्य यः अवयवी भवति, वात परमाणवः यद्यपि अनेकाः सन्ति तेषां वात संज्ञकः अवयवी एकः भवति तस्य समूहः भवितुं नार्हति इति एतस्य तात्पर्यम्। अतः तत्र यत् प्रत्यये कृते सति वात्या इति रूपं न भवितुमर्हति, नहि तर्हि इदानीम् इदं भवति वात्या इति। भाष्यकारः कथयति भवति, वात्या इत्यपि रूपं भवति। कथं भवति? शीघ्रत्वे तु शीघ्रो वातः वात्या इति एवं रूपेण कथ्यते। अतः शीघ्रः वात्या भवति। अत्र किं तात्पर्यम् एतस्य? कैयटः वदति ततश्च वाताच्छैघ्रे इति प्रथम वक्तव्यम् इत्यर्थः। अर्थात यदा वात शब्दस्य प्रयोगः तदैव यदा शीघ्रता भवति, शीघ्रता विषये वात शब्दस्य प्रयोगः, तर्हि पृथक्तया सूत्रं भवतु वाताच्छैघ्रे इत्येवं रूपेण पृथक् सूत्रं भवति। कथम् अत्र पाशादिगणे वात शब्दस्य पाठः पुनरपि स प्रश्नः जाग्रत एव वर्तते। भाष्यकारः कथयति अथवा पृथक् वाता अपि दृश्यन्ते, अर्थात् पृथक् अपि वाताः दृश्यन्ते। कथं पृथक्तया वाताः दृश्यन्ते? तद्यथा पूर्वो वातः, उत्तरो वातः, सर्वतो वातः, वाताः वान्तु, दिशो दश, एवं रूपेण एतेषां प्रयोगः तथा दृश्यते। अर्थात् यद्यपि एकः एव वातः भवति अवयवित्वात्, किन्तु दिग्भेदात् दिग्भेदनिमित्त भेद प्रतिभासात् अनेकाश्रय समूहोपपत्तिः। यथा एकः एव जनः कदाचित् दक्षिणं गच्छति, कदाचित् पश्चिमं गच्छति, कदाचित् पूर्वं गच्छति, कदाचित् उत्तरं गच्छति, तदा तस्य मित्राणि एव भवन्ति। यद् भवन्तः सर्वत्र भवन्ति, तो भवान् सर्वत्र भवति वा एवमपि वक्तुं शक्यते। भवान् सर्वत्र भवति, तो एकः जनः सर्वत्र कथं भवितुमर्हति? तो भिन्नभिन्नकालावच्छेदेन तत्र तत्तद्देशे तस्य उपस्थितेः सत्त्वात् तत्र कालभेदेन अनेकत्र उपस्थितित्वात् यथा तस्य स्वरूपं भवति, तथैव अत्रापि वात इत्यस्यापि अनेक दिगाश्रितत्वात् अत्र अनेके वाताः इत्यभिभूय तेषां समेषां तत्र दिक्षु समुपस्थितानां वातानां यः कश्चन समूहः भवति स समूहः वात्या इति शब्देन वक्तुं शक्यते इति भाष्याशयः। अतएव अत्र भाष्यकारः कहते पूर्वो वातः, उत्तरो वातः,
सर्वतो वातः वातः वान्तु दिशो दशो एवं रूपेण यह व्यवहारः तेन रूपेण जायते एतन् विषये कय्यटः अपि तथैव प्रतिपाद्यते एकस्यापि वातस्य दिग्भेद निमित्त भेद प्रतिपादनात् प्रतिभासात् अनेकाश्रय समूहोपपत्तिः यथा एकापि दिक् सूर्योदयास्तमयाद्युपाधिभेदात् अनेका विपदिश्यते सा दिक् तथा दश दिक् इति यथा व्यवहारः एवमेव तत्र एकः एव वातः तत्र अव्यवित्तेन वर्तते किन्तु तत्र दिग्भेदात् तस्य अनेके स्वरूपाः अनेके स्वरूप विशेषाः भवितुमर्हन्ति एवं रूपेण एतस्य व्याख्यानं भगवता भाष्यकारेण कृतं वर्तते। अग्रे तावत् खल गो रथात् इनित्रकट्यश्च इति सूत्रद्वयं सहैव पठितं वर्तते। काशिका ग्रन्थे तावत् एतत् सूत्रद्वयस्य विषये अत्र उक्तं वर्तते। यथा अत्र खलगो रथात् इत्यस्य खल शब्दात् खलगो रथ शब्देभ्यः यः प्रत्ययः भवति तस्य समूहः इत्येतस्मिन् विषये खलगो रथ शब्देभ्यः इति उक्तं वर्तते। अत्र खलवाचनः ये शब्दाः सन्ति क्षम्यताम् तत्र खल शब्दः गो शब्दः रथ शब्दः एते त्रयः शब्दाः अत्र कथिताः सन्ति। खल गो रथ शब्देभ्यः यः प्रत्ययः भवति यः प्रत्ययः कुत्र भवति तस्य समूहे इत्यस्मिन् विषये भवति। खलानां समूहः खल्या गवां समूहः गव्या रथानां समूहः रथ्या एवं रूपेण अत्र एतस्य तत्र उदाहरणत्रयस्य अत्र विचारः सञ्जातः। अत्र एतेषां खलगो रथ शब्दानां चेत् पाशादिगणे पाठः स्यात् तर्हि एतत् सूत्रम् अनावश्यकं स्यात् किन्तु तत्र एतेषां शब्दानां पाठः नास्ति अतः अत्र एतस्य सूत्रस्य पृथक्तया उपदेशो विहितः भगवता पाणिनिना। अतएव अत्र काशिकाकारः लिखति पाशादिषु अपाठः उत्तरार्थः। कथं पाठः न कृतः तत्र उत्तरसूत्रे अनुवृत्त्यर्थम् अन्यथा अनुवृत्तिर्न स्यात्। कुत्र एतेषाम् अनुवर्तनं भवति इनत्र कट्यचश्च इति सूत्रे भवति। अतएव अत्र उक्तं वर्तते एतत्सूत्रस्य अर्थः खल गो रथ शब्देभ्यः यथा संख्यम् इनि त्र कट्यच इत्येते प्रत्ययः भवन्ति। अर्थात् खल शब्दात् इनि प्रत्ययः गो शब्दात् त्र प्रत्ययः रथ शब्दात् कट्यच प्रत्ययः तेन खलानां समूहः खलिनी गवां समूहः गोत्रा रथानां समूहः रथकट्या एते प्रयोगात्र साधिता भवन्ति। खलगोरथ शब्देभ्यः यथा संख्यम् इनि त्र कट्यच इत्येते प्रत्यया भवन्ति तस्य समूहः इत्येतस्मिन् विषये एवं रूपेण काशिकाकारः प्रतिपादयति। अग्रे तावत् वार्तिकानि अत्र दत्तानि सन्ति। प्रथमं वार्तिकं वर्तते खलादिभ्यः इनिर्वक्तव्यः डाकिनी कुण्डलिनी कुटुम्बनी अर्थात् खलादिभ्यः इत्युक्तम्। खलादिगणे तत्र अनेके शब्दाः सन्ति यथा खल शब्दः तथैव डाक शब्दः कुण्डल शब्दः कुटुम्ब शब्दः। तो अत्र डाक शब्दात् डाकिनी कुण्डल शब्दात् कुण्डलिनी कुटुम्ब शब्दात् कुटुम्बिनी। एवमेव कमलादिभ्यः खण्डच प्रत्ययः भवति। कमल शब्दात् तत्र खण्डच प्रत्ययः भवति। कमलानां समूहः कमलखण्डम् अम्भोजानां समूहः अम्भोजखण्डम्। अत्र कमलादि इत्युक्तम् अर्थात् कमल अम्भोज प्रभृतयः ये शब्दाः सन्ति तेभ्यः अत्र भवति। एवम् अग्रे तावत् कमलादिगणे ये शब्दाः पठिताः तेषां विषये अत्र कथयति। कमल अम्भोज पद्मिनी कुमुद सरोज पद्म नलिनी कैरविणी एते शब्दाः कमलादिगणे पठिताः सन्ति। कमलादिगणः आकृतिगणोऽपि वर्तते। नरकरितुरङ्गाणां स्कन्धच् प्रत्ययः। नर शब्दात् करि शब्दात् तुरंग शब्दात्
स्कंधच प्रत्ययः भवति। नरस्कंधः, नराणां समूहः नरस्कंधः, करीणां समूहः करिस्कंधः, तुरंगाणां समूहः तुरस्कंधः इत्येवम् एते प्रयोगाः अनेन वार्तिकेन साधिताः स्कंधच प्रत्ययान्तेन। एवं तत्र पूर्वादिभ्यः काण्डः प्रत्ययः भवति। पूर्वादि शब्देभ्यः दिग्वाचिभ्यः अत्र काण्ड प्रत्ययः भवति। पूर्वाणां समूहः पूर्वकाण्डं, तृणानां समूहः तृणकाण्डं, कर्मणां समूहः कर्मकाण्डम्। एवं रूपेण एतेषां समेषां तत्र स्वरूपम् अत्र प्रतिपादितम्। भाष्ये तावत् विचारयामः। भाष्ये तत्र अधिकः विचारः अत्र नास्ति, केवलम् एकमेव वार्तिकम् अत्र प्रदत्तं वर्तते। खलादिभ्यः इनि, खलादिगणपठितेभ्यः शब्देभ्यः इनि प्रत्ययः भवति। खलानां समूहः खलनि, डाकानां समूहः डाकनि, कुन्दुमानां समूहः कुन्दुमिनि, कुटुम्बानां समूहः कुटुम्बिनि। एवं रूपेण एते प्रयोगाः अत्र दत्ताः। अग्रे तावत् सूत्रं वर्तते विषयो देशे। विषयो देशे अत्र वयं विचारयामः। अत्र एवं दृश्यते यत् काशिका ग्रन्थे बहूनि वार्तिकानि यानि तत्र कथितानि सन्ति तानि कानिचित् भाष्ये उपलभ्यन्ते, कानिचित् नोपलभ्यन्ते इत्यपि दृश्यते। अथ च एवम् एव तत्र सूत्राणामपि स्वरूपं वर्तते। सूत्राणां यादृशं स्वरूपं बहूनां सूत्राणाम् एवं भूतं वर्तते यत् भाष्ये अथ च वर्तमानष्टाध्यायी ग्रन्थे तादृशं स्वरूपं तेषां न दृश्यते। कानिचित् सूत्राण्यपि तथा न सन्ति। कानिचित् सूत्राणि यानि सूत्ररूपेण तत्र पठितानि सन्ति काशिका ग्रन्थे, तानि तत्र भाष्यग्रन्थे तत्र वार्तिकरूपेण पठितानि सन्ति। एतस्य विवेचनं मध्ये मध्ये भविष्यति। अग्रे तावत् सूत्रं वर्तते विषयो देशे। विषयो देशे इति सूत्रविषये अत्र काशिकाकारः कथयति समूहः इति निवृत्तं। तस्य समूहः इत्यस्य अधिकारः अत्र निवृत्तः। अधुना तत्र किन्तु तस्य इत्यस्य अधिकारः वर्तते। अत्र विषयः तस्य विषयः एव रूपेण, तो तस्य इति षष्ठी समर्थात् विषयः इत्येतस्मिन् अर्थे यथा विहितं प्रत्ययो भवति योऽसौ विषयः देशश्चेत् स भवति। या विषयः सः देशः भवेत् कश्चन। अतएव अत्र काशिकाकारेण कथितं समूहः इति निवृत्तं। षष्ठी समर्थात् विभक्तिः अनुवर्तते, अर्थात् तस्य इत्यस्य अनुवृत्तिः रतः समूह इत्यस्मात् तस्य इत्यनुवर्तते। तो तस्येति षष्ठी समर्थात् विषयः अर्थात् षष्ठ्यन्तात् प्रातिपदिकात् विषयः इत्यर्थे। अत्र यथा विहितं प्रत्ययः भवन्ति किन्तु तत्र तत्र अनिवार्यं भवति यः विषयः सः देशरूपः स्यात्। योऽसौ विषयः देशश्चेत् स भवति एव रूपेण। अत्र विषय शब्दस्य कः अर्थः इत्यपि विषये काचन जिज्ञासा भवति। अत्र काशिकाकारः कथयति विषय शब्दोऽयं बहुर्थः। विषय शब्दः अयं बहुर्थः वर्तते। क्वचित् ग्राम समुदाये वर्तते विषयो लब्धः इति, क्वचित् इन्द्रियग्राह्ये वर्तते अर्थात् इन्द्रियाणां यः विषयः सोऽपि इन्द्रियग्राह्यः यः ग्राह्यं यत् वस्तु स तत्र तस्य इन्द्रियस्य विषयरूपेण वर्तते। चक्षुर्विषयः रूपम् इति। क्वचित् अत्यन्तशीलिते ज्ञेये भवति, यथा अत्र देवदस्य विषयः अनुवाको इति। क्वचित् अन्यत्र अभावेपि वर्तते, यथा मत्स्यानां विषयः तत्र जलम्, मत्स्याः तत्र जलातिरिक्तस्थल विशेषे भवन्ति, अतः अत्र तस्मिन् विषये वर्तते। तत्र देशग्रहणं
अत्र कस्मिन् विषयार्थे वर्तते इत्यर्थः। उच्यते अत्र देशग्रहणं ग्राम समुदाय प्रतिपत्त्यर्थम्। अत्र विषय देश शब्देन ग्रामस्य ग्रहणं स्यात्, ग्राम समुदायस्य ग्रहणं स्यात्। तो ग्राम समुदायस्य प्रतिपत्त्यर्थम् अत्र वर्तते। यथा शिवीन अत्र देशानां ग्राम समुदायो देशः तात्पर्यमित्थमाह। ग्राम समुदायो देशः। देशः कः भवति? यत्र ग्राम समुदायः भवन्ति। यतो जनाः अधिकाः जनाः अत्र ग्रामे एव भवन्ति। यद्यपि साम्प्रतं नगराणां वृद्धिः जायते, अतः नगराः तत्र नगराण्यपि बहूनि वर्तन्ते, तथापि अत्र ग्रामशब्दः अत्र नगराणामपि तत्र उपलक्षकः। तेन ग्राम इत्युक्ते ग्रामसमूहः नगरसमूहः इत्येव वक्तुं शक्यते। ग्रामसमुदाय प्रतिपत्त्यर्थं यथा शिवीनां विषयः देशः शैवः, उष्ट्राणां विषयः देशः औष्ट्रः। यत्र उष्ट्राः भवन्ति अधिकाः, एवं देवता देशः। यत्र शिव तत्र शिवीनां समूहः यत्र वर्तते, शिवयः अधिकाः वर्तन्ते, यत्र शिवयः अधिकाः भवन्ति यत्र, एवं रूपेण अत्र स्वरूपं भवति एतेषां तत्र विषयः। एवमेव एतेषां विषये अत्र तत्र विचारः अत्र सञ्जातः वर्तते। गन्धारीणां विषयः गान्धारः, एवमेव तत्र अङ्गानां विषयः आङ्गाः, वङ्गानां विषयः वाङ्गाः, एवं रूपेण अत्र तत्र शुग्नानां विषयः स्रौघ्नाः, पुण्डानां विषयः पौण्ड्राः, एवं रूपेण एतेपि शब्दाः अत्र पदमञ्जर्यां कथिताः सन्ति। देश इति किं? देवदत्तस्य विषयानुवाकः। अत्र देशः नास्ति, ग्रामसमूहरूपदेशः नास्ति, अतः अत्र देवदत्त इति शाद् अणप्रत्यय दैवदत्तः अनुवाकः इति न भवति। तत्र समूह इति विषयः, अन्यत्र विषय इति विषयः। देवदत्तस्य विषयः अनुवाकः इत्युक्ते अत्र दैवदत्तो विषयः अनुवाकः इति न भवति। तत्रेदमिति तस्येदमिति सूत्रेण भवति। तद् भवितुमर्हति, किन्तु अनेन न भवितुमर्हति। एवं रूपेण अत्र विचारः काशिकग्रन्थे जातः। विषयोदेशे इति सूत्रविषये अत्र भूयान् विचारः भाष्ये वर्तते। भाष्यकारः कथयति विषयाभिधाने जनपदे लुप् बहुवचन विषयात्। विषयाभिधाने जनपदे लुप् भवति बहुवचन विषये लुप् भवति। विषयाभिधाने जनपदे लुप् भवति बहुवचन विषयात् वक्तव्यः। बहुवचन विषयात् लुप् वक्तव्यः जनपदे विषये। यथा अंगानां विषयो देशः, अंगाः वंगाः सुह्याः पुण्ड्राः। अत्र अंगानां विषयो देशः इति विग्रहे तत्र अणप्रत्ययः भवति, किन्तु अत्र बहुत्वविवक्षायाम् अत्र लुप् भवति। यतो जनपदवाचिनः अपि एते सन्ति, तो जनपदविषयाः ये सन्ति तेषां लुप् भवति। अत्र अंगाः वंगाः सुह्याः पुण्ड्राः एवं रूपेण अत्र एवं रूपेण विषय अत्र एवं रूपेण प्रतीयते। किन्तु अत्र निवास विषये तत्र तथा न तत्र अंगानां निवासः जनपदः इत्यतः स्वामिभावः न प्रतीयते। अंगानां विषय इत्यत्र स्वामिभावः प्रतीयते, न तु निवासार्थः। अतः जनपदे लुप् इति चातुरार्थिकस्य लुप् विधीयमानः विषयेन प्राप्नोति इति वचनम्। अत्र प्रश्नः भवति, यदा जनपदे लुप् इति सूत्रेणैव लुप् स्यात्, पृथक्तया विषयाविधाने जनपदे लुप् बहुवचन विषयात् इति वार्तिककथनस्य का आवश्यकता? तद्विषये कैयटः प्रतिपादयति यद् जनपदे लुप् इति सूत्रेण यत् लुप् भवति तत्र चातुरार्थिकाः ये प्रत्ययाः कथिताः तेषां जनपदे विषये लुप् भवति। अत्र विषये विधीयमानः यः प्रत्ययः वर्तते तस्य लुप् न भवितुमर्हति इति कृत्वा अत्र विषयाविधाने जनपदे लुप् बहुवचन विषयात् इति वार्तिकेन अत्र लुक् साधितः वर्तते इति कथनस्य आशयः। बहुवचनादिति प्रतीकमादाय कैयटः कथयति बहुवचनान्तात् शब्दात् परस्य प्रत्ययस्य लुक् भवति इत्यर्थः।
अर्थात एक वचन विषयेण भवति तात्पर्यम् एवं वर्तते यथा अंगस्य विषयः आंगः इति भवितुमर्हति देशः आंगः देशः अंगयोः विषयः आंगौ इत्येव भवितुमर्हति किन्तु अंगाना विषयः इत्युक्ते तु अंगाः भंगाः कलिंगाः एव रूपेण एव भविष्यति गान्धर्यादिभ्यो वा इति वक्तव्यम् गान्धारः गान्धारयः वासातः वासातयः शैवः शिवयः अर्थात गंधारी वासी गांधारी एवं तत्र वसति एवमेव शिवि शब्द अत्रापि तत्र एकवचन विषये तु भवति अत्र अण् प्रत्ययः एवं गंधारीणां समूहः गान्धारः वसतीनां समूहः अत्र वासातः एवं तत्र वसातीनां समूहः क्षमता वसातीनां समूहः वासातः इति भवति शिवीनां समूहः शैवः किन्तु बहुत्ववीक्षायां तत्र लुक् भवति तेन गान्धारयः वसातयः शिवयः एते प्रयोगाः भवन्ति अत्र अतएव अत्र एतद् विषये कैयटः एतत् सम्यक् वचनं कथयति गन्धारस्य अपत्यं गान्धारिः तस्य अपत्यानि साल्वेय गान्धारिभ्यां च इति अण् प्रत्ययः भवति तस्य लुक् भवति ततो गान्धारीणां विषयः इति अण् प्रत्ययः ततः तस्य लुप् भवति अत्र लुप् युक्तवत् इत्यत्र लिंग संख्याति देशो विजायते एवं रूपेण कैयटः एतत्र प्रतिपादयति अग्रे तावत् एकदेशी वार्तिकं वर्तते राजन्यादिभ्यो वा भूय राजन्यादि शब्देभ्यः भूय प्रत्ययः भवति अत्र राजन्यानां विषयः राजन्यकः विकल्पेन भूय प्रत्ययः भवति तत्र अभावे अण् प्रत्ययः भवति तेन राजन्याः इति भवति नहीं क्षम्यताम् अत्र भूय भवति अत्र बहुत्वविवक्षायाम् अत्र लुक् अपि भवति अतएव एकत्वविवक्षां राजन्यकः बहुत्वविवक्षां राजन्याः इति भवति एवमेव अत्र दैव यातु शब्दः दैव यातूनां समूहः दैव यातवकः इति भवति बहुत्वविवक्षायां दैव यातवाः इति भवति दैव यातो शब्दः वर्तते यातु शब्दः नहीं दैव यातु शब्द यातव शब्दः वर्तते एवमस्ति एवं वैल्व वनादिभ्यो नित्यं वैल्व वनादि शब्देभ्यः भूय नित्यं भवति वैल्व वनकः आम्बरीषपुत्रकः आत्मकामेयकः विल्लु वनानां विषयः अम्बरीषपुत्राणां विषयः आत्मकामेयानां विषयः इति विग्रहे अत्र वैल्ववचनादिभ्यः अनेन नित्यं भूय भवति अत्र एतद् विषये भाष्यकारः कथयति यत् भवन्तः राजन्यादिभ्यो भूय बैलवचनादिभ्यो नित्यम् इति यत् एतद् वार्तिकद्वयं पृथक्तया तस्य प्रयोगस्य सिद्धये यद् भवान् कथितवान् तर्हि एतद् वार्तिकद्वयं तदर्थं वक्तव्यं वा तत्तर्हि इदं बहुवक्तव्यम् उच्यते न वा विधेयस्य निवास विषयत्वात् निवास विवक्षायां लु विषय विवक्षायां प्रत्ययः इति वार्तिकम् तत्र भाष्यकारः व्याख्याति वार्तिकम् इदं न वा वक्तव्यम् अर्थात् अनयोः वार्तिकयोः उपदेशस्य आवश्यकता नास्ति किं कारणम् अविधेयस्य निवास विषयत्वात्
अर्थात यह अत्र तत्र विषयत्वेन अत्र निवासदेशः तत्र गृह्यते। सोऽस्य निवासः तस्य निवासः इत्यनेनैव अत्र स्यात्, पृथक् अत्र करणस्य आवश्यकता नास्ति। तो अत्र किं कारणम्? अभिधेयस्य निवास विषयत्वात् यद् अभिधेयं सनिवासश्च विषयश्च। अभिधेयस्य निवास विषयत्वात् निवास विवक्षायाम् अत्र लुप भवति, विषय विवक्षायाम् अत्र प्रत्ययः भविष्यति। एवं तर्हि प्रयोजनम् एतद् ज्ञास्यामि, इह नित्यो विधिः, इह विभाषा भवति। अनेन ज्ञायते यत्र एतत् ज्ञास्यामि इह नित्यो विधि भवति, इह विकल्पेन विधि भवति। एतत् प्रयोजनम् दत्तं, तदा उच्यते एतदपि नास्ति प्रयोजनम्। तर्हि कथं स्यात्? उच्यते यावता यद् अभिधेयं स्वनिवासश्च विषयश्च। यतोहि अत्र यत् अभिधेयं वर्तते स निवासः भवति, विषयोऽपि भवति। अभिधेयस्य निवास विषयत्वात् निवास विवक्षायाम् अत्र लुप् स्यात्, विषय विवक्षायां प्रत्यये भवति। तात्पर्यं किमस्ति? अत्र यः लुप् भवति, अत्र जनपदे लुप् इति सूत्रेण तस्य मुख्यं तात्पर्यं किं वर्तते, कथं लुप् भवति कथं न भवति इत्तावत् विचारणीयं भवति। तत्र तावत् चतुरार्थिक प्रत्यय विषये लिखितं वर्तते यत् तस्य स्वरूपम् अत्र भवति, तस्य समूहः इति तत्र तु अस्त्येव, अन्ये तत्र प्रत्ययाः सन्ति, तेषामपि विवरणं तेन रूपेण अत्र प्राप्यते। अतः अत्र तेषां तथा अत्र ग्रहणं क्रियते। यदा अत्र तस्य निवासः इति सूत्रं वर्तते, अदूरभवश्च इति सूत्रं वर्तते, एवं रूपेण एते चातुरार्थिक प्रत्ययाः तत्र कथिताः सन्ति। तेषां विषये एव तत्र यदा अत्र पूर्वं कथितः तस्य समूहः, ते निर्वृत्तं, तस्य निवासः, अदूरभवश्च, एवं एते प्रत्ययाः तेन रूपेण कथिताः सन्ति। तेषां विषये एव एतत् विचारः अत्र वर्तते। तत्रैव अग्रे तत्र सूत्रं वर्तते जनपदे लुप् इति। जनपदे लुप् इति सूत्रं कथयति जनपदे वाच्ये चातुरर्थिकस्य लुप् स्यात्, अर्थात् तस्य समूहः, तेन निर्वृत्तं, तस्य निवासः, अदूरभवश्च। एतैः सूत्रैः ये चत्वारः अर्थाः दर्शिताः, तेषु अर्थेषु तेन तेन सूत्रेण ये ये प्रत्ययाः भवन्ति, तत्र ये जनपदवाचिनः शब्दाः, तेभ्यः एते प्रत्ययाः यदा चतुरार्थिके विहिताः भवन्ति, तेषां तत्र जनपदवाचिनां वाचिभ्यः शब्देभ्यः तस्य चातुरार्थिकस्य प्रत्ययस्य लुग् भवति। अनेन किम् आयातम्? तत्र चातुरार्थिकेभ्यः अर्थेभ्यः भिन्नः यः अर्थः, तस्य विषये लुक् न भवति। तात्पर्यं किम्? राजन्यानां देशः, निवासः, राजन्यानां विषयः, देशः चेत् भवति, तत्र मूय प्रत्ययः भवति, विषयः देशः तत्र भवति, तर्हि भवति। केवलं विषयः इत्युक्ते निवासः इत्युक्ते निवासः देशः यदा इत्थं विग्रहः क्रियते तदा अत्र लुक् भवति। यदा च विषयः निवासत्वेन वर्तते किल देशत्वेन अत्र कथितः वर्तते, तदा भूयि प्रत्ययः भवति इति भाष्यस्य तात्पर्यं वर्तते। अतः भाष्यकारः कथयति यावता यद् अभिधेयं स निवासश्च विषयश्च। अभिधेयस्य निवास विषयत्वात् निवास विवक्षायां लुप् भवति, किन्तु अत्र यः देशः सः विषयत्वेन गृहीतः वर्तते, तदा विषय विवक्षायां प्रत्यय अर्थात् भूमि प्रत्ययः एव भवति इति एतस्य तत्र सूत्रस्य तात्पर्यं वर्तते। फलतः अनयैव रीत्या
भूय रहितस्य प्रयोगस्य भूय प्रत्यय सहितस्य प्रयोगस्य स्थितिर्भवति तात्पर्यम् इदं भवति यदा निवास इति विवक्षा वर्तते तदा राजन्यः इति प्रयोगः भवति यदा देश विवक्षितः भवति विषयत्वेन तदा राजन्यकः इति रूपं जायते एवं रूपेण एतस्य व्याख्यानं भगवता भाष्यकारेण विहितम् अग्रे तावत् सूत्रं वर्तते सोऽस्यादिरिति छन्दसः प्रगाथेषु एतस्य विषये अत्र भाष्यकार काशिकाकारः कथयति सह इति समर्थ विभक्ति अर्थात प्रथमान्तः यः प्रातिपदिकः तस्मात् अत्र आदिः इत्यर्थे सह आदिः अस्य इति विग्रहे अस्य इति प्रत्ययार्थः सह आदिः अस्य इत्यर्थे अत्र अस्य इति प्रत्ययार्थः आदिः इति प्रकृति विशेषणम् तर्हि इति करणं किमर्थम् इति करणः विवक्षार्थः वर्तते छन्दसा इति प्रकृति निर्देशः प्रगाथेषु इति प्रत्ययार्थ विशेषणम् सः इति प्रथमा समर्थात् अस्य इति षष्ठ्यर्थे यथा विहितं प्रत्ययो भवति यत् प्रथमा समर्थं छन्दश्चेत् तदादिः भवति इति तात्पर्यम् यत् तदस्येति निर्दिष्टं प्रगाथाश्चेत् ते भवन्ति अर्थात यत् तत् अस्य इति निर्दिष्टं यत् तत् प्रगाथाश्चेत् ते भवन्ति इति करणः ततश्चेत् विवक्षा यथा पंक्तिः आदिः अस्य प्रगाथस्य पंक्तिः आदिः अस्य प्रगाथस्य इति विग्रहे अत्र पंक्ति शब्दात् अण प्रत्यय कृते सति पांक्तः इति रूपं सिद्ध्यते एवमेव अनुष्टुप् छन्दः प्रगाथः अस्ति अस्य इति विग्रहत्रापि अण प्रत्यय कृते सति अनुष्टुभः जागत् एवं जगति छन्दः आदिः अस्ति अस्य प्रगाथस्य इति जागतः प्रगाथः एवं रूपेण अत्र सर्वेषां तत्र स्वरूपं सिद्ध्यते आदिः इति किम् अनुष्टुप् मध्यमस्य प्रगाथस्य तो अनुष्टुप् अस्ति अस्य मध्यमस्य प्रगाथस्य एतद् विग्रहे अनुष्टुप् मध्यमः अस्य प्रगाथस्य इति विग्रहे अत्र न भवति तर्हि आदिः अत्र नास्ति छन्दसः इति किं छन्दसः विषयः स्यात् अत्र उदुत्य शब्दः आदिः अस्य प्रगाथस्य अत्र उदुत्य शब्दः इति वर्तते अत्र प्रगाथ विषये वर्तते किन्तु अत्र उदुत्य इति शब्दः छन्दोवाची नास्ति अतः अत्र न भवति प्रगाथेषु इति किं पंक्तिः आदिः अस्य अनुवाकस्य तत् प्रगाथः नास्ति यत् अनुवाकः वर्तते अत्र प्रगाथ शब्दस्य किं तात्पर्यं वर्तते अनुवाक इति शब्दस्य किं तात्पर्यं वर्तते इत्यपि चिन्तनीयमस्ति अत्र एतद्विषये काशिकाकारः कथयति प्रगाथ शब्दस्य सर्वत्र प्रयोगः अनुवाकेषु भवति तर्हि कुत्र भवति प्रगाथ शब्दः क्रिया निमित्तकः क्वचिदेव मंत्र विशेषे वर्तते प्रगाथ शब्दः क्रिया निमित्तकः वर्तते तत्र यस्यां क्रियायां तत्र स्वरूपं मंत्र समूहस्य तिष्ठति तत्र विषये प्रगाथ शब्दस्य प्रयोगः भवति अतएव अत्र लिखितं प्रगाथ शब्दः क्रिया निमित्तकः क्वचिदेव मंत्र विषये क्वचित् विशिष्ट अर्थे यत्र द्वे ऋचौ अत्र प्रग्रथनेन तिस्रः क्रियन्ते अत्र द्वे ऋचौ वर्तेते किन्तु प्रगथनेन तिस्रः क्रियन्ते कदाचित् सप्रगथनात् प्रकर्षगानात् वा तत्र प्रगाथा उच्यते
अर्थात द्वौ मंत्रौ भवतः प्रग्रथनेन तौ द्वौ मंत्रौ त्रयः क्रियन्ते प्रगथनात् अथवा प्रकर्षगानाद् वा उच्चारणाद् वा प्रगाथ उच्यते तात्पर्यम् एवं भवति। अत्र अयं विषयः सामवेदे तेन रूपेण प्रयुज्यते यतो हि गायनादिकं कार्यं तत्र ऋग्यजुः योग्य अथर्वणि न भवति अस्मात् हेतोः तथा उक्तं वर्तते। छन्दसः प्रत्ययविधाने नपुंसके स्वार्थ उपसंख्यानम् छन्दसः प्रत्ययविधाने नपुंसके स्वार्थ अर्थात नपुंसकलिंगं भवति त्रिष्टुवेव त्रैष्टुवं जगति एव जागतम् एव रूपेण। इत्थम् अयं विचारः एतस्मिन् सूत्रे काशिका ग्रन्थे समागतः। भाष्यकारः अत्र किं कथयति? भाष्यकारः केवलम् एकमेव वार्तिकम् अत्र व्याख्याति। कथयति छन्दसः प्रत्ययविधाने नपुंसकात् स्वार्थ उपसंख्यानम् अर्थात छन्दोवाचिनः शब्दात् यदा प्रत्ययविधानं भवति स्वार्थे यदा तदा नपुंसकं भवति नपुंसकात् उपसंख्यानं करणीयं। यथा छन्दसः प्रत्यये नपुंसकात् स्वार्थ उपसंख्यानं करोति यथा त्रिष्टुवेव त्रैष्टुवम् अनुष्टुवेव आनुष्टुवम् जगति एव जागतम् अत्र अण् प्रत्ययः सर्वत्र वर्तते नपुंसकलिङ्गं च जायते। तो एवं रूपेण एतस्य सूत्रस्य व्याख्यानं भाष्ये वर्तते। अग्रे तावत् सूत्रं वर्तते तदधीते तद्वेद। एतस्य सूत्रस्य विषये तावत् अत्र काशिकाकारः कथयति तत् इति द्वितीया समर्था अतः तत् इत्यनेन द्वितीयान्तं प्रातिपदिकं द्वितीयान्तः शब्दः क्रियते। अधीते वेद इति अर्थविशेषः। तत्र एतयोः अर्थयोः यथा विहितः प्रत्ययः भवति यथा विहितं प्रत्ययः भवति यथा छन्दोधीते छान्दसः व्याकरणमधीते वेत्ति वा वैयाकरणः छन्दोधीते वेत्ति वा छान्दसः निरुक्तमधीते वेत्ति वा नैरुक्तः एवं रूपेण एव निमित्तानि वेदः नैमित्तः मुहूर्तमधीते वेत्ति वा मौहूर्तः उत्पातमधीते वेत्ति वा औतुपातः एवं रूपेण एते प्रयोगाः साधिताः वर्तन्ते। द्विस्तद्ग्रहणम् अधीयान विदुषोः पृथग् विधानार्थम् अत्र उभयोः ग्रहणं कथं वर्तते अधीते इति वेद इति द्विस्तद्ग्रहणम् अधीयान विदुषो यः अध्ययनं करोति तस्य विषयेऽपि सः प्रयोगः स्यात् यः च तद्विषयकः विद्वान् वर्तते तस्य विषयेऽपि अत्र अयं प्रयोगः स्यात्। एतदर्थम् अत्र अधीते इत्यस्यापि वेद इत्यस्यापि उभयोः प्रयोगः अत्र वर्तते। अत्र भाष्यकारः अपि एवमेव अत्र सम्यक् प्रतिपादयति। किं वा भाष्यकारस्य यत् प्रतिपादनं वर्तते तस्यैव अनुवादः काशिकाकारेण विहितः वर्तते। यतो हि भाष्यकारः अपि तथैव चिन्तयति किमर्थम् इमौ उभौ अर्थौ निर्दिश्येते अधीते इति वेद इति उच्यते। न यो अधीते वेत्ति वेत्यपि असौ यस्तु वेत्ति अधीतेपि असौ। यः तत्र पूर्वम् अध्ययनं कृतवान् साम्प्रतं नैव अधीते सोऽपि तद्विषयकः विद्वान् भवति। यथा कश्चन एवं भूतः जनः वेदम् अधीतवान् साम्प्रतं तत्र वेदस्य अध्ययनं न करोति वेदं जानाति तर्हि सः अत्र वैदिकः भवति तत्र ठक् प्रत्ययः भवति। एवं कश्चन वर्तते यः अत्र तत्र व्याकरणम् अधीतवान् साम्प्रतं व्याकरणस्य कुत्रापि अध्ययनं न करोति स्वाध्यायादिकं करोति। अध्ययनं नाम गुरुमुखोच्चारणानुच्चारणपूर्वकग्रहणं तदेव अध्ययन तत्र स एव अध्ययनपदार्थः वर्तते। एवं रूपेण उभयोः ग्रहणं वर्तते। यः अधीते वेत्ति वेत्ति अप्यसौ यस्तु वेत्ति अधीतेप्यसौ यः जानात्यपि अध्ययनमपि करोति सर्वेषां कृते इति वर्तते।
तात्पर्यं यह न योधीते वेति अपि असौ। एवं रूपेण तात्पर्यं किं वर्तते, अर्थात यो अधीते वेति अपि असौ, यह अध्ययनं न करोति किंतु असौ वेत्ति, यस्तु वेत्ति अधीतेऽपि असौ। तो एवं रूपेण तत्र एतयोः तत्र समावेशः आवश्यकः नास्ति। तात्पर्यम् इत्थं वर्तते, यः न यो अधीते वेत्यपि सौ, यः अध्ययनं न कृतवान् स न जानाति, यश्च तत्र जानाति स अध्ययनं कृतवान्। अतः केवलम् अधीते इत्येव कथनीयं, वेद वा इत्येव कथनीयम्। अत्र अनयोः उभयोः समावेशः किमर्थः वर्तते इति विषये अत्र प्रश्नः। भवति कश्चित् सम्पाठं पठति न च वेत्ति, कश्चित् च वेत्ति न च सम्पाठं पठति। तात्पर्यं किं भवति? अत्र तात्पर्यं वर्तते ग्रन्थादि विषये। यदा कश्चन तत्र लघुसिद्धान्तकौमुदीं कौमुद्याः पाठं करोति, तो पाठं करोति सः, तर्हि अधीते इति तस्य विषये तात्पर्यं भवति। किन्तु यतोहि तस्य अर्थानुसन्धानपूर्वकं साधनिकादिकं न ज्ञातवान्, तर्हि वेत्ति इत्यर्थः तस्य कृते न भवति। अत एव अत्र उच्यते भवति कश्चित् सम्पाठं पठते न च वेत्ति, कश्चिच्च वेत्ति न च सम्पाठं पठति। यतोहि सः सम्यक्तया अधीतवान्, तस्य कृते सम्पाठकरणस्य तादृशी आवश्यकता न भवति कदाचित्। अत्र सम्पाठं पठति इत्यर्थः अर्थनिरपेक्षं स्वाध्यायं पठति इत्यर्थः इति तात्पर्यं कैयटः वदति। सम्पाठं पठति अर्थात् तत्र अर्थनिरपेक्षं स्वाध्यायं पठति इत्यर्थः। अत्र कश्चिच्च वेति न सम्पाठं पठति, अर्थानुसन्धानपूर्वकम् अध्ययनं करोति इत्यर्थः। अतः उभयोः विषये तत्र तादृशः प्रयोगः न स्यात् चेत् अधीते इति वेद इति उभयोः तत्र समावेशः न भवितुमर्हति इति तात्पर्यम् आयाति। अग्रे तावत् सूत्रं वर्तते कृतूक्थादि सूत्रान्ताठक। कृतूक्थादि सूत्रान्ताठक इति सूत्र विषये अत्र काशिकाकारः कथयति यत् कृतुविशेषवाचिभ्यः उक्थादिभ्यः सूत्रान्ताच्च ठक प्रत्ययः भवति। तदधीते तद्वेद इत्येतस्य विषये एतत्सूत्रम् अण् प्रत्ययस्य अपवादः। यथा अग्निष्टोमम् अधीते वेद वा आग्निष्टोमिकः अत्र ठक् प्रत्ययः। एवं वाजपेयम् अधीते वेत्ति वा वाजपेयिकः। एवमेव उक्थादिभ्यश्च यथा उक्थम् अधीते वेत्ति वा औक्थिकः। लोकायतं वेत्ति अधीते वा लौकायतिकः। एवं सूत्र यथा वार्तिक सूत्रम् अधीते वार्तिक सूत्रिकः। संग्रह सूत्रम् अधीते सांग्रह सूत्रिकः। एवमेव सूत्रान्तात् अकल्पादिरिष्यते। अतः सूत्रग्रहणं तु वर्तते किन्तु अकल्प अर्थात् कल्पसूत्रं न स्यात्। कल्पसूत्रं नाम तत्र यथा श्रौतसूत्रम् एवमेव गृह्यसूत्रम् शूल्यसूत्रम् धर्मसूत्रम् एते ये कल्पग्रन्थाः सन्ति तत्र ठक् प्रत्ययः न भवति। कल्पसूत्रं विहिते काल्पसूत्र अत्र अण् प्रत्ययः भवति, अणे भवति। उक्तशब्दः केषुचिदेव सामसरूढः। उक्तशब्दः के सर्वत्र सामे नास्ति, केषुचिदेव सामसरूढः वर्तते। यज्ञायज्ञीयात् परेण यानि गीयन्ते न तानि अधीयाने प्रत्ययः इष्यते। यज्ञायज्ञीयात् परेण यानि गीयन्ते न च तानि अधीयाने प्रत्ययः इष्यते। किं तर्हि सामलक्षणे औक्थिक्ये वर्तमानः उक्तशब्दः प्रत्ययम् उत्पादयति। अर्थात् सामलक्षणः यत् औक्थिक्ये वर्तते, सामलक्षणे औक्थिक्ये वर्तमानः यः उक्तशब्दः तत्रैव प्रत्ययः भवति। उक्तम् अधीते
औत्थिकः तत्र भवति और औत्थिक्यम अधीते इत्यर्थः। औत्थिक्य शब्दाच्च प्रत्ययः न भवति कथम अनभिधानात्। अग्रे तावत् वार्तिकम् अत्र उपात्तं वर्तते विद्या लक्षण कल्प सूत्रान्तादिति वक्तव्यम्। अत्र विद्या लक्षण यथा वायस विद्या सर्प विद्या गोल विद्या अश्व लक्षण विद्या अत्र एवं रूपेण। तो अत्र वायस विद्याम अधीते वेत्ति वा वायस विद्यिकः अत्रापि ठक् प्रत्ययः भवति। एवं सर्व विद्याम वेत्ति अधीते वा सर्प विद्यिकः गो लक्षण विद्याम अधीते वेत्ति वा गौ लक्षणिकः अश्व लक्षणम अधीते अश्व लक्षणिकः मातृकल्पम अधीयते अधीते पराशर कल्पम अधीते। अत्र कल्पान्ता कल्पसूत्र कल्पान्ता सूत्रान्ता इत्युक्तं वर्तते। अत्र कल्पान्त शब्दः अयं वर्तते। मातृकल्पम अधीते पराशर कल्पम अधीते तो मातृ कल्पिकः पाराशर कल्पिकः विद्या च नांग छत्र धर्म संसर्ग त्रिपूर्वा। अत्र विद्यात्वेन यद् गृहीतं वर्तते तत्र आंग छत्र धर्म संसर्ग त्रिपूर्वा अत्र गृहीता वर्तते। अंग विद्याम अधीते आंग विद्या अत्र न भवति विद्या विषये अत्र अण प्रत्ययः भवति। छत्र विद्याम अधीते वेत्ति वा छात्र विद्या धर्म विद्याम अधीते वेत्ति वा धार्म विद्या संसर्ग विद्याम अधीते वेत्ति वा सांसर्ग विद्या त्रिविद्याम अधीते वेत्ति वा त्रैविद्या अत्र सर्वत्र अण प्रत्ययः भवति। एवं आख्यायनाख्यायिकेतिहास पुराणेभ्योष्ठग वक्तव्यः। आख्यान शब्दात् आख्यायिक शब्दात् इतिहास शब्दात् पुराण शब्दात् अत्र ठक् प्रत्ययः भवति। तो आख्यानाख्यायिकयोः अर्थग्रहणम् अत्र आख्यानाख्यायिकोः अत्र अर्थग्रहणं भवति। अत्र एवं रूपेण अत्र विचार एवं इतिहास पुराणयोः स्वरूप ग्रहणं भवति। यदा अत्र यावक्रीतिका यावक्रीति आख्यानमधीते यावक्रीतिका प्रियंगो आख्यानमधीयते प्रयंगविकः एवं वासव दत्ताम आख्यायिकाम अधीते वासव दत्तिकः एवमेव सुमनोत्तराम आख्यायिकाम अधीते सौमनोत्तरिकः इतिहासम अधीते ऐतिहासिकः पुराणम अधीते वेत्ति वा पौराणिकः। एवं रूपेण एतेषां रूपाणि भवन्ति। सर्वसादेर्द्विगोश्च तो अत्र यह शब्दः सर्वपूर्वकः एवं सपूर्वकः वर्तते। एवं द्विगु समस्त शब्दः वर्तते। तत्र ल प्रत्ययः भवति। यथा सर्ववेदः सर्वतन्त्रः अत्र सर्ववेदमधीते सर्ववेदः सर्वतन्त्रविधीते सर्वतन्त्रः सवार्तिकमधीते सवार्तिकः ससंग्रहमधीते संग्रहः एवं द्वौ वेदौ अधीते इति द्विवेदः पंच व्याकरणानि अधीते इति पंच व्याकरणः एवं रूपेण एतस्य स्वरूपं सिद्ध्यति। अग्रे तावत् तत्र वर्तते वार्तिकम् अनुसूर लक्ष्य लक्षणे च। अनुसूर नाम ग्रंथः। अनुसूः कश्चन ग्रंथ विशेषः। तत्र तम ग्रंथम अधीते सः आनुसूनुकः। तो अनुसूः लक्ष्य एवं तत्र लक्ष्य लक्षण शब्दः। लक्ष्यम अधीते लाक्षिकः लक्षणम अधीते लाक्षणिकः एवं रूपेण एते शब्दाः प्रसारिताः वर्तन्ते। इकन बहुलम पदोत्तर पदात् अत्र पदोत्तर पद शब्दात् इकन प्रत्ययः भवति। यदा पूर्वपदम अधीते पूर्वपदिकः अत्र इकन प्रत्ययः। शतषष्टेः शिकन पथो बहुलम अत्र शतपूर्वक यः पथिन शब्दः षष्टि पूर्वकः यः पथिन शब्दः
तत्र शिकन इति प्रत्ययः भवति। अत्र शतपथम अधीते शतपथिकः शतपथिकी इति एवं रूपेण अत्र स्त्रीत्व विवक्षा है। एवमेव षष्टिपथम अधीते षष्टिपथिकः षष्टिपथिकी बहुलग्रहणात् अण अपि भवति शातपथः शाष्टिपथः एवं रूपेण। अत्र उक्तादिगणे केषां केषां प्रातिपदिकानां स्वरूपं वर्तते तदुच्यते उक्त लोकायत न्याय न्यास निमित्त पुनरुक्त निरुक्त यज्ञ चर्चा धर्म क्रमेतर लक्षण संहिता पद क्रम संघात वृत्ति संग्रह गुणागुण आयुर्वेद सूत्रांतादकल्पादेः विद्यालक्षण कल्पांतात् विद्याचानंग शत्र धर्म संसर्ग त्रिपूर्वा आख्यानाख्येक इतिहास पुराणेभ्यष्टक सर्वसादेर्द्विगोश्चलः अनुसूर लक्ष्य लक्षणे च द्विपदी ज्योतिषी अनुपद द्विपदी ज्योतिषी अनुपद अनुकल्प अनुगुण इकन बहुलम पदोत्तर पदात् शतषष्ठे शिकन पथो बहुलम। एतानि तत्र गणसूत्राणि सन्ति। सूत्रांतादकल्पादेः प्रभृतीनि येषां व्याख्यानं पूर्वं जातम् आसीत्। तो एवं रूपेण एतस्य सूत्रस्य व्याख्यानम् अत्र काशिका ग्रन्थे वर्तते। भाष्यकारः अत्र किं प्रतिपादयति इति तु वक्तव्यमासीत्, किन्तु समयः अधिकः सञ्जातः, अतः अत्रैव विरम्यते। तत्र श्वः तत्र अष्टमी इति भवति, परश्वः एतस्मिन् विषये अत्र व्याख्यानं भविष्यति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।